साधु साधु साधु। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। बुद्धं शरणं गच्छामि, धम्मं शरणं गच्छामि, संघं शरणं गच्छामि। द्वितीयंपि बुद्धं शरणं गच्छामि, द्वितीयंपि धम्मं शरणं गच्छामि, द्वितीयंपि संघं शरणं गच्छामि, तृतीयंपि बुद्धं शरणं गच्छामि, तृतीयंपि धम्मं शरणं गच्छामि, तृतीयंपि संघं शरणं गच्छामि। साधु साधु साधु। इतिपिसो भगवारहं सम्मा सम्बुद्धो विचाचरणसम्पन्नो सुगतो लोकविदु। अनुत्तरो पुरिसधम्मसारथि सत्तादेवमनुसानं बुद्धो भगवाति। स्वाख्यातो भगवता धम्मो सन्दिट्ठिको अकालिको एहिपस्सिको औपनायिको पश्चातं वेदितव्यो विन्युहीति। सुपटिपन्नो भगवतो सावकसङ्घो उजुपटिपन्नो भगवतो सावकसङ्घो न्यायपटिपन्नो भगवतो सावकसङ्घो सामीचिपटिपन्नो भगवतो सावकसङ्घो। यदिदं चत्तारि पुरुषयुगानि अट्ठपुरेशपुग्गलान् ईश भगवतो सावकसङ्घो। आहुनेयो पाहुनेयो दक्षिणेयो
अंजलिकरणीयो अनुत्तरं पुण्यं खेतं लोकस्साति विपस्सिसनमथु चक्षुमन्तस्य सिरिमतो सीखीसपीनमथु सर्वभूतानुकम्पिनो वेशभूषणमथु नहातकसतपस्सिनो नमथु ककुसन्धस्य मार्सेनापमदिनो कोणगमनस्य नमथु ब्राह्मणस्य उसीमतो कश्यपस्य नमथु विपमुक्तस्य सबधि अंगिरसस्य नमथु शक्यपुत्रस्य सिरिमतो यो इमं धम्ममदेशेसि सर्वदुःखापनुदनन् ये चापि निभूतालोके यथा भूतं विपश्यिषुं ते जना अपि सूना महान्तावितशारदा हितं देवमनुष्यानं यं नमस्सन्ति गौतमं विचाचरणसम्पन्नं महन्तं वितशारदं विचाचरणसम्पन्नं बुद्धं वन्दामि गौतमन्ति। सुखिनो वत अर्हन्तो तन्नते न विजति अस्मिमानो समुच्छिन्नो मोहजालं पदालितम् अनेजं ते अनुपता चित्तं तेषां अनाविलं लोके अनुपलिता ते ब्रह्मभूता अनासवा पञ्चखण्डे परिन्याय सतसद्धम्मगोचरा पाशंसियासपुरीसा पुत्रबुद्धस्य ओरसा सत्तरत्नसम्पन्ना तेषु शिक्षासु शिक्षिता अनुविचरन्ति महावीरा पहीन भयभैरवा दशहङ्गैः सम्पन्ना महानागा समाहिता एते खो सेठलोकस्मिन् तन्हते सन्न विजति असेखज्ञानम् उपनम् अन्तिमोऽयं समुच्चयो यो सारो ब्रह्मचर्यस्य तस्मिन् अपरपचया
विधासु न विकम्पन्ति विपमुत्ता पुनर्भवा दन्तभूमि अनुपता ते लोके विजिताविनो उदन्तीयं अपाचीनं नन्दिते संनविचति नन्दति ते सिंहनादं बुद्धालोके अनुत्तरादि। साधु साधु साधु। समत बुद्ध किच्चोसो कुशीनारायणीभूतो धातुभेदमभेदञ्च अधिष्ठाय महादयो उन्निशं चतुरोदाठा अखकाद्वे च सत्तिमा असंभिन्ना च तासवा शेषभिन्ना च धातुयो भिन्नमुग्गपमाना च भिन्नतण्डुलसन्निभा महन्ता मज्जिमा चैव खुद्दिका सासपूपमा महन्ता सुवर्णवर्णा च मज्जिमा मुत्तिकल्पभा खुद्दिका कुन्दवर्णा च सब्बवन्दामि धातुयो महन्ता पञ्चनाली च मज्जिमा पञ्चनाली च छनाली खुद्दिका चैव सब्बवन्दामि धातुयो अष्टदोनं चक्षुमोतो शरीरे सप्तदोनं जम्बुद्वीपे महेन्ति एकं च दोनं पुरीसवरोत्तमस् रामगामी नागराजा महेन्ति एका हि दाठा तिदिवे हि पूजिता एकापन गन्धारपुरे महीयति कालिङ्गरण्यो विजिते पुरेकं एकं पुनः नागराजा महेन्ति तस्यैव तेजेन अयं वसुन्धरा अयागसेठेः मही अलङ्कता एवं इमं चक्षुमोतो शरीरं सुसकतं सकतसकतेः देवीन्दनागिन्द नरिन्दपूजितो मनुष्यसेठेः तथैव पूजितो तं वन्दाम पञ्जलिका भवित्वा बुद्धो हवे कप्पसत्तेः दुर्लभो वन्दामि चेतियं सब्बं सब्बठानेः प्रतिष्ठितं शारीरिकधातु
महाबोधिं बुद्धरूपं सकलं सदा यस्समूले निसिन्नो वा सब्बारे विजयं अकां पतो सब्बन्युतं सत्था वन्दे तं बोधिपादिपम् इमे ते महाबोधि लोकनाथेन पूजिता अहं पीते नमस्सामि बोधिराजा नमस्तु ते। घनसारपदितेन दीपेन तमधंसिना तिलोकदीपं सम्बुद्धं पूजयामि तमोनुदं सुगन्धिकाय वदनम् अनन्तगुणगन्धिना सुगन्धिनाहं गन्धेन पूजयामि तथागतं वर्णगन्धगुणोपेतं एतं कुसुमसन्तति पूजयामि मुनिन्दस्य सिरिपादसरोरुहे पूजेमि बुद्धं कुसुमेन नेन पुण्येन निमित्तेन लभामि मोक्षं पुष्पं मिलायति यथा इदं मे कायो तथा याति विनाशभावं सुगन्धशीतलं कपं प्रसन्नमधुरं शुभं पानीयमेतं भगवा पतिगह्णातुमुत्तमम् अधिवासेतु नो भन्ते भोजनं परिकल्पितम् अनुकम्प उपादाय पतिगह्णातुमुत्तमम् अधिवासेतु नो भन्ते गिलानपच्चयम् इमम् अनुकम्प उपादाय पतिगह्णातुमुत्तमम् अधिवासेतु नो भन्ते सर्वश्रद्धाय पूजितम् अनुकम्प उपादाय पतिगह्णातुमुत्तमम् साधु साधु साधु। समन्ता चक्रवालेषु अत्र गच्छन्तु देवता सद्धम्मं मुनिराजस सुनन्तु सगमोखदं परितसवनकालो अयं भदन्तां परितसवनकालो अयं भदन्तां परितधम्मसवनकालो अयं भदन्ताम् अविद्यापच्चया संहारपच्चया विज्ञानं विज्ञानपच्चया नामरूपं नामरूपपच्चया सलायतनं सलायतनपच्चया फस्सो
फस्सपच्चया वेदना वेदनापच्चया तन्हा तन्हापच्चया उपादानम् उपादानपच्चया भवो भवपच्चया जाति जातिपच्चया जरामरणं शोकपरिदेव दुःखदो मनस्सुपायासा सम्भवन्ति एवमेतस्य केवलस्य दुःखखण्डस्य समुदयो होति अविचायत्वेव अशेषविरागनिरोधा संहारनिरोधो संहारनिरोधा विज्ञाननिरोधो विज्ञाननिरोधा नामरूपनिरोधो नामरूपनिरोधा सलायतननिरोधो सलायतननिरोधा फस्सनिरोधो फस्सनिरोधा वेदनानिरोधो वेदनानिरोधा तन्हानिरोधो तन्हानिरोधा उपादाननिरोधो उपादाननिरोधा भवनिरोधो भवनिरोधा जातिनिरोधो जातिनिरोधा जरामरणं शोकपरिदेव दुःखदो मनस्सुपायासा निरुझन्ति एवमेतस्य केवलस्य दुःखखण्डस्य निरोधो होति अनेक जाति संसारं संधाविसं अनिविसं गहकारकं गवेसन्तो दुःखजाति पुनः पुनः गहकारक दिठोसि पुनगेहं न काहसि सब्बाते फासुका भग्गा गहकुटं विसङ्खितं विसङ्खारगतं चित्तं तन्हानं खयमज्जगाति साधु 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 एवं मे सुतं एकं समयं भगवान् सावधियं विहरति जेतवने अनाथपिण्डिकस्य आरामे अथ को अन्यतरा देवता अभिकन्ताय रतिया अभिकन्तवन्ना केवलिकपं जेतवनं ओभासित्वा येन भगवातेनुपसङ्कमित्वा भगवन्तं अभिवादयित्वा एकमन्तं अट्ठासि एकमन्तं ठिताकोसा देवता भगवन्तं गाथाय अजभासि बहुदेवा मनुष्या च
मङ्गलानि अचिन्तयु आकङ्क्षमानासोत्थानं ब्रूहि मङ्गलमुत्तमम् असेवनाच बालानं पण्डितानं च सेवना पूजा च पूजनीयानं एतं मङ्गलमुत्तमं पतिरूपदेशवासो च पुब्बे च कतपुण्यता अर्थसम्मापनिधि च एतं मङ्गलमुत्तमं बाहुसचञ्च सीपञ्च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमुत्तमं मातापितु उपट्ठानं पुत्रदारससङ्गहो अनाकुलाच कम्मन्ता एतं मङ्गलमुत्तमं दानं च धम्मचर्या च ज्ञातकानं च सङ्गहो अनवज्जानि कर्माणि एतं मङ्गलमुत्तमम् आरति विरति पापा मज्जपाना च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमं गारवो च निवातो च सन्तुष्टि च कथमुन्नता गारवो च निवातो च सन्तुष्टि च कथन्युता कालेन धम्मसवनं एतं मङ्गलमुत्तमं खन्ति च सुवचसता समनानं च दर्शनं कालेन धम्मसाकच्छा एतं मङ्गलमुत्तमं तपो च ब्रह्मचर्यं च आर्यसच्छानदर्शनं निब्बानसच्चिकिरिया च एतं मङ्गलमुत्तमं फुट्ठस्स लोकधम्मेहि चित्तं यस्य न कम्पति अशोकं विरजं खेमं एतं मङ्गलमुत्तमम् एतादृशानि कृतवान् सर्वथमपराजिता सर्वथं सोऽधिं गच्छन्ति तं तेषां मङ्गलमुत्तमं ते एतेन सच्चेन सुवति होतु साधु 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 करणीयमथ कुशलेन यन्तं सन्तं पदं अभिसमीच सको उजुच सुहुजुच सुवचो च समुदो अनतिमानि सन्तु सको च सुभरो च अपकीचो च सल्लहुकौति सन्तीन्द्रियो च निपको च अपगभ्भो कुलेषु अननुगीधो न च खुद्धं समाचरे किञ्चि येन विन्यो परे उपवदेयुं सुखिनो वखेमिनो हन्तु
સભ્ય સત્તા ભવન્તુ સુખિતા એકે જ પાનભૂતથી તસાવા થાવરાવા અનવશેષા દીઘાવા એ મહંતાવા મચ્છિમારસ્કાનુકથુલા દીઠાવા એવ અદીઠા એ ચ દૂરે વસંતિ અવિદૂરે ભૂતાવા સભવેશીવા સભ્ય સત્તા ભવન્તુ સુખિતા ન પરો પરં નિકુબેથ નાતિમન્યેથ કથચિનં કંચી વ્યારોસના પટિગસન્યા નન્યમન્યસ દુઃખમિચ્છેય માતા યથા નિયં પુત્તં આયુષા એકપુત્તમનુરખે એવંપિ સર્વભૂતેષુ માનસં ભાવયે અપરિમાણં મેतं ચ સર્વલોકાસ્મિં માનસં ભાવયે અપરિમાણં ઉધં અધોચ તિર્યં ચ અસંભાદં અવીરં અસ્પતં તીઠં ચરં નિસિન્નો વા સયાનો વા યાવતસ્સ વિગતમિથો એतं સંતિ અદિઠ્ઠેય બ્રહ્મમિतं વિહારં ઇદમાહુ દીઠિં ચ અનુપગમ્યશીલવા દર્શનેન સંપન્નો કામેષુ વિનયગેધં નહિ જાતુ ગભસેયં પુનરેતીતિ એતેન સચ્ચેન સુવતિ હોતુ પરિतं યં ભનંતસ્સ નિસિન્નઠાન ધોવનં ઉદકં વિનાશેતિ સબ્બમેવ પરિસયં સોત્થિનાગભૌઠાનં યં ચ સાધેતિ થંખને તેરસ અંગુલિમાલસ લોકનાથેન ભાસિतं કપટાયી મહાતેજં પરિतं तं ભનામહે યતોહં ભગિની અરિયાય જાતો નાભિજાનામિ સંચેચપાનં જીવિતા ઓરોપેતા તેન સચ્ચેન સોત્થિતે હોતુ સોત્થિગભસાતિ એતેન સચ્ચેન સુવતિ હોતુ સાધુ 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 વિરૂપખ્યેહિ મેतं એરાપતેહિ મે ચાપ્યાપુત્તેહિ મેतं કન્ના ગૌતમકેહિ ચ અપાદકેહિ મેतं દીપાદકેહિ મે ચતુપદેહિ મેतं બહુપદેહિ મે મામં અપાદકો હિંસી
मामं हिंसीद्विपादको मामं चतुपदो हिंसी मामं हिंसी बहुपदो सब्बे सत्ता सब्बे पाना सब्बे भूता च केवला सब्बे भद्राणि पश्यन्तु मा कञ्चित् पापमागमा अपमानो बुद्धो अपमानो धम्मो अपमानो संघो पमानवन्तानि शिरीषपानि अहिविचिका सतपदी उन्ननाभि सरभूमुसिका कथा मे रक्षा कथा मे परिता पटिकं मन्तु भूतानि सोऽहं नमो भगवतो नमो सत्तनं सम्मा सम्बुधानन्ति एतेन सज्जेन सुवति होतु साधु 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 कायेन वाचा चित्तेन पमादेन मया कृतम् अच्चयं खममे भन्ते भूरिपन्या तथागत कायेन वाचा चित्तेन पमादेन मया कृतम् अच्चयं खममे धम्म सन्दिठिक अकालिक कायेन वाचा चित्तेन पमादेन मया कृतम् अच्चयं खममे संघ पुण्यं खेतं अनुत्तर साधु साधु साधु